ಓಂ ನಮೋ ನಾರಾಯಣಾಯ ಶ್ರೀಮ ನಾರಾಯಣೀಯಂ ದಶಕನಾಲೆ ಅಷ್ಟಾಂಗ ಯೋಗೌ ತಲ್ ಸಿದ್ಧಿ ಪ್ರಕಾರೌ ಕಲ್ಯ ದಾಮಮ ಕುರುಷ್ಯಾತವದಿಂ ಕಲ್ಯ ದೇವವದುವಾಸನಂ ೇಯಾ ಸ್ಪಷ್ಟಮಷ್ಟ ವಿದ ष्टयाशु तव तुष्टिमाप्नुया ब्रह्मचर्यदृढतादिभिर्यमे आप्लवादिनियमैश्च पाविदा कूर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्परा तारमन्तरनुचिन्त्य सन्ततं प्राण भियम्यनर्मला इन्द्रियाणि विषया तदा प्रहस्ते अस्महे भवदुभासनोन्मुखा अस्फुटे वभुषिते प्रयत्नदो धारये मुहुर्मुहु। तेन भक्तिरसमन्तरार्द्रदा उद्धुमे मबध्रिचिन्तगा विस्फुटावयवभेदसुन्दरं तुदप्पु सुचीरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरस्तादृशाश्रया ध्यायतां सगला सा मधुरात्मनां सान्द्रमोदरसरूपमादरं ब्रह्मरूपमयि ते बभासदे तल्समासुदनरूपिणीं स्थितिं तुल्समाधिमयि विश्वनायगा आश्रिता पुनरदपयुच्चिदा पारभे महि जधारणाधिकम् इत्थमभ्यसननर्बलोलसा त्वत्परात्मसुखकल्पितोत्सवा मुक्तभक्तकुलमौलिदां गदा सञ्जरेमशुखनारदादिव तुल्समाधिविजये तु य क्रमेण वा योगवश्यमनिलं षडाश्रये तु नयत्यजासु सुप्नया शनै लिङ्गदेर्घमभिसन्ध्यजन्नदो ईह्यते त्वयि परे निराग्रहा ऊर्धलो गुरुगीतुमूर्धता सार्धमेव करणैर्निरीयते अग्निवासरलवलर्षभक्षगैरुत्तरायणजुषा च दैवते दे। प्रापि दोर्विपदं भवत्परो मोदवान् आसीथो ये यथा शेषवत्रदहनोष्मणार्द्रदे ई यदे भवदुभाशयस्तथा वेदसा पदमधापुरैव वा तत्र वा तव पदे धसन् प्रागृदप्रलययेदि स्वेच्छया खलु पुरा विमुच्यते जगदण्डमोचसा तस्य चाक्षितिपयो महोनिल ओ महत्प्रकृतिसप्तकावृति तत्तदात्मकतया विशन् सुखी यादिते ते पदमनावृतं विभो ಅರ್ಚಿಗತಿ ಮೇ ದೃಶಿಂ ವ್ರಜನ್ ವಿಚುನ ಜಗಲ್ಪದೇ ಸಚಿದಾತ್ಮಗುಣೋದಯರಂದಮನಿಶ ಪಾಹಿ ಮಾಂಸ ಗೋವಿಂದ ನಾಮ ಸಂಕೀರ್ತನ ಗೋವಿಂದ ಹರಿಗೋವಿ